दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नातिहरं वन्दे स्मतृगामी सनोवतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामी सनोवतु शरनागतदीनाता परित्राणपरायणं नारायणं विभुं वन्दे स्मतृगामी सनोवतु सर्वानद्धहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मतृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसा तापप्रशमनं वन्दे स्मतृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मतृगामी सनोवतु जन्मसंसारबन्धग्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मतृगामी सनोवतु जयलाभयशः कामा धातु दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमं प्रपटेत् सुकृति भवेत् ॐ साई श्री साई जय जय साई जय गुरुदत्ता श्रीगुरुदत्ता दत्तात्रेयां श्रीदत्तस्तवमुं श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीपादवल्लभनृसिंहसरस्वती श्रीगुरुदत्तात्रेय नमः ॐ साई श्री साई जय जय साई जय गुरुदत्ता श्रीगुरुदत्ता दत्तात्रेयां श्रीदत्तस्तवमुं श्रीगणेशाय नमः శ్రీ సరస్వత్యై నమ శ్రీ పాదవల్లభ నృసింహ సరస్వతి శ్రీ గురుదత్తాత్రేయ నమ ఈ స్తోత్రమును ప్రతినిత్యము భక్తి శ్రద్ధ విశ్వాసములతో పదకొండు సార్లు పఠించిన శ్రీ సాయికృపకు పాత్రులగుదురు